नमस्ते मित्राणि संभाषणकृतं वार्तावाहिनी संस्कृत कार्यक्रमाय स्वागतं याहरामि। मित्राणि भवन्तः सर्वेपि जानन्ति एव संभाषण संस्कृत माध्यमेन वयम् अस्माकं संभाषणकृतं वार्तावाहिनी नित्यं निरन्तरं सातत्यं च नानान् विधान् विषयान् श्रावयति इति अस्माकं संभाषणकृतं वार्तावाहिनी तत्र तावत् संस्कृतभाषा अक्षराणां पदानां वाक्यानां स्तोत्राणां सूत्राणां तत्र प्रचाराय प्रसाराय पूर्णरूपेण कटिबद्धः अस्ति इति। मित्राणि अद्य इंटर् फलितानां सर्वेषामपि तत्र प्रकाशनम् अभवत्। मित्राणि भवन्तः सर्वेपि जानन्ति वा 9 लक्षजनाः तत्र तावत् इंटर् मध्ये प्रथमवर्षं द्वितीयवर्ष तत्र रूपेण द्वितीय MPC BPC CEC एतान् सर्वान् विषयान् स्वीकृत्य पठितवन्तः। तत्र 7 लक्ष छात्राः द्वितीयभाषारूपेण संस्कृतं स्वीकृत्य पठितवन्तः। तत्र भवन्तः सर्वेपि जानन्ति वा संस्कृतभाषायां तत्र तावत् अधिकान् अङ्कान् प्राप्य सर्वेपि तत्र बालाः इंटर् छात्राः आनन्दतुल्यः भूत्वा तत्र प्रसन्नरूपेण कालं यापयन्तः भवन्ति इति। मित्राणि इंटर् मध्ये संस्कृतम् अस्ति किन्तु पाठशालायां संस्कृतं नास्ति। केवलं वर्षद्वयं यावत् इंटर् मध्ये संस्कृतम् अधीत्य ते उत्तमान् अङ्कान् प्राप्नुवन्ति। यदि बाल्यतः संस्कृतं भवति तर्हि ते संस्कृतेन उत्तम वक्तारः कवयः पंडिताः ऋषयः च भूत्वा संस्कृत संभाषणस्य प्रचारे प्रसारे तत्र व्याप्तये च ते नव तरुणाः तरुण्यः च तत्र तावत् किं वदामः परिश्रमं कुर्वन्ति। अतः अस्माकं संभाषणकृतं वार्तावाहिनी माध्यमेन अहं प्रभुत्वजनान् अधिकारिजनान् सामान्यजनान् सर्वविधजनान् अपि अहं प्रार्थयामि यत् पाठशालातः तत्र तावत् आङ्ग्लभाषा इव संभाषणकृतम् अनिवार्यरूपेण संस्थाप्य संस्कृतभाषा अक्षराणि पदानि वाक्यानि स्तोत्राणि सूत्राणि यदि बालान् बोधयेम तर्हि संस्कृतस्य अस्माकं भारतदेशस्य वेदानां वेदाङ्गानां उपनिषत् रामायण महाभारतानां एतेषां सर्वेषामपि महान् विकासः भवति। अतः प्रभुत्व अधिकारिणः एवमेव राजकीय नायकाः भवन्तः सर्वेपि पुरतः आगच्छन्तु। संभाषण संस्कृत माध्यमेन पुनः नानाविध आधुनिक सांकेतिक विषयान् वयं बालान् बोधयित्वा अखण्ड संस्कृत संभाषण गृहस्य समाजस्य विद्यालयस्य मन्दिरस्य मठस्य पीठस्य च प्रचाराय तत्र तावत् पीठे संस्कृत भाषा गुरुशिष्यान् योजयित्वा संस्कृत संभाषणस्य प्रचारं वयं कर्तुं किं वदामः तत्र तावत् सुमुखाः उन्मुखाः च भवेम। मित्राणि राजकीय नायकाः यदि भवन्तः सर्वेपि किं संकल्पयन्ति निश्चयेन विद्यालयेषु तत्र संस्कृतभाषा गुरुशिष्याः आविर्भूताः भूत्वा संस्कृतेन ते गणितशास्त्रं रसायनशास्त्रं भौतिकशास्त्रं सर्वाण्यपि शास्त्राणि उक्त्वा पारङ्गताः च भूत्वा अखण्ड संस्कृतभाषायाः संभाषणस्य विश्वमपि सृष्टुं शक्नुवन्ति। अतः अहं संभाषणकृतं वार्तावाहिनी यशस्वी संस्कृत न्यूस् चैनल पक्षतः सर्वान् अपि जनान् निवेदयामि यत् वयं मिलित्वा सम्भूय प्रेम्णा अनुरागेण च प्रेमास्पद हृदयेन च संभाषण संस्कृतस्य किं वदामः तत्र श्रवणस्य एवं पठनस्य लेखनस्य संभाषणस्य कौशलवर्धनार्थं वयं पाठशालातः एव आङ्ग्लभाषा इव विद्यालयेषु सर्वेषु विद्यालयेषु संभाषणकृत विषयं योजयित्वा शताङ्कानां विषयं योजयित्वा शताङ्कानां पाठ्यप्रणालिकां योजयित्वा संस्कृत संभाषणस्य व्याप्तिविषये तत्र प्रचारं प्रसारं च कुर्याम। संस्कृत संभाषणं सर्वव्यापी सर्वदर्शी सर्वस्पर्शी तत्र सर्वदर्शी च भवेत्। सर्वेपि मानवाः तत्र तेषां नेत्राभ्यां संस्कृतं एवमेव पश्येयुः कर्णाभ्यां संस्कृतं श्रुयुः मुखेन संस्कृतेन नानाविधान् विषयान् वदेयुः एवमेव हस्तेन संस्कृतं लिखेयुः नित्यं निरन्तरं वने रणे शत्रु जलाग्नि मध्ये महार्णवे पर्वतमस्तके वा सुप्तं प्रमत्तं विषमस्थितं वा रक्षन्ति पुण्यानि पुराकृतानि एतादृशान् श्लोकान् ते कर्णाभ्यां शृणुयुः मुखेन वदेयुः बुद्ध्या च स्मरेयुः इति उक्त्वा अहं संभाषणकृतं वार्तावाहिनी
किं तत्र तावत् सम्पादकः अस्मि डाक्टर् राजेन्द्रप्रसादः। अनतिकाले वयं सम्भाषणसंस्कृतस्य प्रचाराय प्रसाराय तत्र शब्दमञ्जरी धातुमञ्जरी इत्यादिक कक्षाः वयं स्वीकृत्य तरगतिः वयं स्वीकृत्य सर्वानपि विषयमानवान् सम्भाषणसंस्कृतं पाठयितुं वयं संस्कृतवार्तावाहिनी माध्यमेन कटिबद्धाः स्मः इति उक्त्वा भवन्तः सर्वेपि सब्स्क्रैब् कुर्वन्तु, शेर् कुर्वन्तु, संस्कृतं वार्तावाहिनीं परिपालयन्तु, परिवर्धयन्तु। वयं मिलित्वा परिपालयेम, परिवर्धयेम, परिपोषयेम। मित्राणि आधुनिककाले स्टुडियो संस्कृतं स्टुडियो स्थापयितुं धनम् अत्यन्तम् आवश्यकं भवति। अतः भवतः सर्वान् अपि अहं प्रार्थयामि यत् अस्माकं संस्कृतं वार्तावाहिनी दृश्य किं वदामः मन्दिरम् एतत् स्टुडियो इति दृश्यमन्दिरस्य विकासाय परिपूर्णविकासाय भवतां पक्षतः अपि आर्थिकं साहाय्यं कुर्वन्तु इति अहं निवेदयन् पूर्वैकवारम् इंटर् द्वितीयभाषा संस्कृत छात्राणां तत्र इदानीं रिजल्ट् आगतं, फलितानि आगतानि वर्तन्ते इति कारणेन यावन्तः जनाः उत्तीर्णाः अभवन् तेषां सर्वेषामपि अहं शुभाभिनन्दानि प्रकटयामि। ये अनुत्तीर्णाः अभवन् पुनरेकवारं भगवान् संस्कृतं पठितुम् अवकाशं दत्तवान् इति मत्वा भावयित्वा भवन्तः नैराश्यम् अप्राप्य संस्कृत भाषां पुनरेकवारं पठन्तु। भगवान् अवकाशं कल्पितवान् इति विचिन्त्य पुनरेकवारं पठन्तु, नैराश्यं मा प्राप्नुवन्तु इति उक्त्वा भवदीयः डाक्टर् राजेन्द्रप्रसादः संस्कृतं वार्तावाहिनी SSP संस्कृत न्यूस् चैनल तत्र तावत् सम्पादकः अस्मि। पुनरेकवारं सर्वान् अपि मानवान् शुभाशयान् सम्प्रकट्य अहं वाणीतः विरामं स्वीकरोमि। धन्यवादः, नमस्ते।